ಓಂ ಅಹರತ್ತೇನ ತೇನ ಹರದ ಹರತ್ತೇನ ಯಜತ ಯಜತ ತೇನ ಹರದ ಹರತ್ತೇನ ಯಜತ ತೇನ ಯಜತ ಯಜತ ತೇನ ತೇನ ಯಜತ ತತಸ್ತತೋ ಯಜತ ತೇನ ತೇನ ಯಜತ ತತಃ ಅಯಜತ ತತಸ್ತತೋ ಯಜತ ಯಜತ ತತೋ ವೈ ವೈ ತತೋ ಯಜತ ಯಜತ ತತೋ ವೈ ವೈ ತತಸ್ತತೋ ವೈ ಸಸ ವೈ ತತಸ್ತತೋ ವೈ ಸಸ ವೈ ಸ ವಾಚೋ ವಾಚಸ್ಸ ವೈ ಸ ವಾಚಃ ಸ ವಾಚೋ ವಾಚಸ್ಸ ಸ ವಾಚಃ ಪ್ರವದಿತಾ ಪ್ರವದಿತಾ ವಾಚಸ್ಸ ಸ ವಾಚಃ ಪ್ರವದಿತಾ वाचः प्रवदिता वाचो वाचः प्रवदिता भवत् प्रवदिता वाचो वाचः प्रवदिता भवत् प्रवदिता भवत् यो भवत् प्रवदिता भवद्यः प्रवदितेति प्रावदिता अभवद्यो भवदभवद्य एवमेवं यो भवदभवद्य एवं य एवमेवं यो य एवं विद्वान् एवं यो य एवं विद्वान् एवमेवं विद्वान् पञ्चरात्रेण विद्वान् एवमेवं विद्वान् पञ्चरात्रेण विद्वान् पञ्चरात्रेण यजते पञ्चरात्रेण विद्वान् पञ्चरात्रेण यजते पञ्चरात्रेण यजते पञ्चरात्रेण यजते प्रवदिता यजते पञ्चरात्रेण यजते प्रवदिता पञ्चरात्रेणेति पञ्चरात्रेण यजते प्रवदिता यजते प्रवदितैव प्रवदिता यजते प्रवदितैव प्रवदितैव वाचो वाच एव प्रवदितैव वाचः प्रवदितेति प्रावदिता एव वाचो वाच एवैव वाचो भवति वाच एवैव वाचो भवति वाचो भवत्यथो अथो भवति वाचो भवत्यथो अथो भवति भवत्यथो एनमेनमथो भवति भवत्यथो एनम् अथो एनमेनमथो अथो एनं वाचो वाच एनमथो अथो एनं वाचः अथो इत्यथो एनं वाचो वाच एनमेनं वाचस्पतिष्पतिर्वाच एनमेनं वाचस्पतिः वाचस्पतिष्पतिर्वाचो वाचस्पतिरिति दिपतिर्वाचो वाचस्पतिरिति पतिरिति दिपतिष्पतिरित्याहुराहुरिदिपतिष्पतिरित्याहुः इत्याहुराहुरिति इत्याहुरनाप्तो न आप्त आहुरिति इत्याहुरना आप्तः आहुरनाप्तो न आप्त आहुराहुरना आप्तश्चतुरात्रश्चतुरात्रो न आप्त आहुराहुरना आप्तश्चतुरात्रः अना आप्तश्चतुरात्रश्चतुरात्रो नाप्तो न आप्तश्चतुरात्रोतिरिक्तोतिरिक्तश्चतुरात्रो नाप्तो न आप्तश्चतुरात्रोतिरिक्तः चतुरात्रोतिरिक्तश्चतुरात्रश्चतुरात्रोतिरिक्तश्चतुरात्रश्चतुरात्रोतिरिक्तश्चतुरात्रः चतुरात्र इति चतुरात्रः अतिरिक्तश्चतुरात्रश्चतुरात्रोतिरिक्तोतिरिक्तश्चतुरात्रोऽथाथ षड्रात्रोतिरिक्तोतिरिक्तश्चतुरात्रोऽथा अतिरिक्त इत्यतिरिक्तः षड्रात्रोऽथाथ षड्रात्रश्चतुरात्रोऽथ वै वा अथ षड्रात्रश्चतुरात्रोऽथ वै षड्रात्र इति षड्रात्रः अथ वै वा अथाथ वा एष वा अथाथ वा एषः वा एष वै वा एष सम्प्रति सम्प्रत्येष वै वा एष सम्प्रति सम्प्रत्येष एष सम्प्रति यज्ञो यज्ञः सम्प्रत्येष एष सम्प्रति यज्ञः सम्प्रति यज्ञो यज्ञः सम्प्रति यज्ञो यज्ञः सम्प्रति यज्ञो यतो सम्प्रतीति सम्प्रति यज्ञो यज्ञो यत्पञ्चरात्रः पञ्चरात्रो यज्ञो यत्पञ्चरात्रः यत्पञ्चरात्रः पञ्चरात्रो यत्पञ्चरात्रो यो यः पञ्चरात्रो यत्पञ्चरात्रो यः पञ्चरात्रो यो यः पञ्चरात्रः पञ्चरात्रो य एवमेवं यः पञ्चरात्रः पञ्चरात्रो य एवं पञ्चरात्र इति पञ्चरात्रः य एवमेवं यो य एवं विद्वान् एवं यो य एवं विद्वान् एवमेवं विद्वान् पञ्चरात्रेण विद्वान् एवमेवं विद्वान् पञ्चरात्रेण विद्वान् पञ्चरात्रेण यजते पञ्चरात्रेण विद्वान् पञ्चरात्रेण यजते पञ्चरात्रेण यजते पञ्चरात्रेण यजते सम्प्रति यजते पञ्चरात्रेण यजते सम्प्रति पञ्चरात्रेणेति पञ्चरात्रेण यजते सम्प्रति यजते सम्प्रत्येवैव सम्प्रति यजते सम्प्रत्येव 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 यज्ञेनैव सम्प्रति सम्प्रत्येव यज्ञेन
सम्प्रतीति सम्प्रति एव यज्ञेन यज्ञेनैवैव यज्ञेन यजते यजते यज्ञेनैवैव यज्ञेन यजते यज्ञेन यजते यजते यज्ञेन यज्ञेन यजते पञ्चरात्रः पञ्चरात्रो यजते यज्ञेन यज्ञेन यजते पञ्चरात्रः यजते पञ्चरात्रः पञ्चरात्रो यजते यजते पञ्चरात्रो भवति भवति पञ्चरात्रो यजते यजते पञ्चरात्रो भवति पञ्चरात्रो भवति भवति पञ्चरात्रः पञ्चरात्रो भवति पञ्च पञ्च भवति पञ्चरात्रः पञ्चरात्रो भवति पञ्च पञ्चरात्र इति पञ्चरात्रः भवति पञ्च पञ्च भवति भवति पञ्च वै वै पञ्च भवति भवति पञ्च वै वै पञ्च पञ्च वा ऋतव ऋतवो वै पञ्च पञ्च वा ऋतवः वा ऋतव ऋतवो वै वा ऋतवः संवत्सरः संवत्सर ऋतवो वै वा ऋतवः संवत्सरः ऋतवः संवत्सरः संवत्सर ऋतव ऋतवः संवत्सर ऋतुष्मृतुषु संवत्सर ऋतव ऋतवः संवत्सर ऋतुषु संवत्सर ऋतुष्मृतुषु संवत्सरः संवत्सर ऋतुष्वेवै वर्तुषु संवत्सरः संवत्सर ऋतुष्वेव संवत्सर इति संवत्सरः।